ओम अस्य श्री शिवकवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः अनुष्ठुप्छन्दः श्री सदाशिवरुद्रो देवता ह्रीं शक्तिहिरं कीलकं श्रीं ह्रीं क्लीं बीजं श्री सदाशिवप्रीत्यर्थे शिवकवचस्तोत्रमन्त्रजपे विनियोगा अथन्यासः ओम नमो भगवते ज्वलज्वालामालिने ओम ह्रां सर्वशक्तिधाम्ने ईशानात्मने अंगुष्ठाभ्यां नमः। ओम नमो भगवते ज्वलज्वालामालिने ओम नम ह्रीं नित्यतृप्तिधाम्ने तत्पुरुषात्मने तर्जनीभ्यां नमः। ओम नमो भगवते ज्वलज्वालामालिने ओम मं ह्रूं अनादिशक्तिधाम्ने अघोरात्मने मध्यमाभ्यां नमः। ओम नमो भगवते ज्वलज्वालामालिने ओम शिं रैं स्वतन्त्रशक्तिधाम्ने वामदेवात्मने अनामिकाभ्यां नमः। ओम नमो भगवते ज्वलज्वालामालिने ओम वां रौं अलुप्तशक्तिधाम्ने सद्योजातात्मने कनिष्ठिकाभ्यां नमः। ओम नमो भगवते ज्वलज्वालामालिने ओम यं रः अनादिशक्तिधाम्ने सर्वात्मने करतलकरपृष्ठाभ्यां नमः। एवं हृदयादि अथ ध्यानं वज्रदोष्ट्रं त्रिनयनं कालकण्ठं अरिन्दमं सहस्रकरमत्युग्रं वन्दे शम्भुम् उमापतिम् अथ परं सर्वपुराणगुह्यं निःशेषपापौघोरं पवित्रं जयप्रदं सर्वविपत्प्रमोचनं वक्ष्यामि शैवं कवचं हितायते। वृषभोवाच नमस्कृत्वा महादेवं विश्वव्यापिनीमीश्वरं वक्ष्ये स्वमयं वरम सर्वरक्षाकरं नृणां शुचौ देशे समासीनो यथावत्कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छुमव्ययं हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्प्रानन्दमयं महेशं ध्यानावधूताखिलकर्मबन्धश्चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षां मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा अणोरणीयानुरशक्तिरेकः स ईश्वरः पातु भयादशेषात् यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गृशोष्टमूर्तिः योपां स्वरूपेण नृणां करोति सञ्जीवनं सोतमां जलेभ्यः कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः सकालरुद्रोदमां दवाग्नैर्वात्यैर्भीतेरखिलाच्चतापात् प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः चतुर्मुखस्तत्पुरुषस्त्रिनेत्रप्राच्यां स्थितं रक्षतु माम् अजस्त्रं कुठारवेदाङ्कुशपाशशूलकपालढक्काक्षगुणान्दधानः चतुर्मुखो नीलरुचिस्त्रिनेत्रपायादघोरो दिशि दक्षिणस्यां कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयङ्कः त्रक्षश्चतुर्वक्त्र उरुप्रभावः सद्योधिजातो वतु मां प्रतीच्यां वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कस्मानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीचां दिशि वामदेवः वेदाभयष्टाङ्कुशपाशटङ्ककपालढक्काक्षकशूलपाणिः सितद्युतिः पञ्चमुखोऽवतान्मामिशानोर्ध्वं प्रमप्रकाशः मूर्धानमव्यान्मम चन्द्रमौलिर्भालं ममाव्यादथ भालनेत्रः नेत्रे ममाव्याद्भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः पायाच्छ्रुति मे श्रुतिगीतिकीर्तिः कपोलमव्यात् सततं कपाली वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजुह्वा कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः दुर्मूलमव्यान्मम धर्मबाहुर्वक्षस्थलं दक्षमखान्तकोव्यात् ममोदरं पातु गिरीन्द्रधन्वा मध्यममाव्यान्मदनान्तकारी हेरम्बतातो मम पातु नाभिं पायात्कटिं धुर्जरीश्वरो मे उरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात् जङ्घायुगं पुङ्गवकेतुरो व्यात् पादो ममाव्यात् स्रुवन्द्यपादः महेश्वरः पातु दिनादियामे मम मध्ययामे वतु वामदेवः त्रिलोचनः पातु तृतीययामे वृषध्वजः पातु दिनान्त्ययामे पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम् अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिः स्थितं मां तदन्तरे पातु पतिपशूनां सदाशिवो रक्षतु मां समन्तात् तिष्ठन्तमव्याद्भुवनैकनाथः पायद्व्रजन्तं प्रमथादिनाथः
वेदान्तवेद्योतपां निषण्णं मामव्ययप्पातु शिवस्यानं मार्गेषु मां रक्षतु नीलकण्ठशैलादिदुर्गेषु परत्रयारी अरण्यवासादिमहाप्रवासे पायान् मृगव्याध उदारशक्तिः कल्पान्तकाटोपपटुप्रकोपस्फुटाट्टहासोश्चलिताण्डकोशः घुरारिसेनार्णवदुर्निवार महाभयाद् रक्षतु वीरभद्रः अत्यश्वमातङ्गघटावरूथ सहस्रलक्षायुतकोटिभीषणम् अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृडोघोरकुठारधारया निहन्तु दस्यन् प्रलयार्नलार्चरित् ज्वलत्त्रिशूलं त्रिपुरान्तकस्य शार्दूलसिंहराक्षवकादिहिंस्त्रान् सन्त्रासयत्वीशधनुप्पिनाकः दुःस्वप्नदुःशकुनदुर्गतिदौर्मनस्य दुर्भिक्षदुर्व्यसनदुःसह दुर्यशांसि उत्पादतापविषभीतिमसद्ग्रहार्तेर्व्याधीश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सर्वमन्त्रस्वरूपाय सर्वयन्त्राधिष्ठिताय सर्वतन्त्रस्वरूपाय सर्वतत्त्वविदूराय ब्रह्मरुद्रावतारिणे नीलकण्ठाय पार्वती मनोहरप्रियाय सोमसूर्याग्निलोचनाय भस्मोद्धुलितविग्रहाय महामणिमुकुटधारणाय माणिक्यभूषणाय सृष्टिस्थितिप्रलयकालरौद्रावताराय दक्षाध्वरध्वंसकाय महाकालभेदनाय मूलाधारैकनिलयाय तत्त्वातीताय गंगाधराय सर्वदेवाधिदेवाय षडाश्रयाय सकलवेदान्तसाराय त्रिवर्गसाधनाय अनन्तकोटिब्रह्माण्डनायकाय अनन्तवासुकितक्षककर्कोटक शङ्खकुलिकपद्ममहापद्मेत्यष्टमहानागकुलभूषणाय प्रणवस्वरूपाय चिदाकाशाय आकाशदिक्स्वरूपाय ग्रहनक्षत्रमालिने सकलाय कलङ्करहिताय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकसंहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवेदान्तपारगाय सकललोकैकवरप्रदाय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजावासाय निराभासाय निरामयाय निर्मलाय निर्लोभाय निर्मदाय निश्चिन्ताय निरहङ्काराय निरङ्कुशाय निष्कलङ्काय निर्गुणाय निष्कामाय निरुपप्लवाय निरवध्याय निरन्तराय निष्कारणाय निरन्तकाय निष्प्रपञ्चाय निस्सङ्गाय निर्द्वन्द्वाय निराधाराय निरागाय निष्क्रोधाय निर्मलाय निष्पापाय निर्भयाय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्तुलाय निस्संशयाय निरञ्जनाय निरुपमविभवाय नित्यशुद्धबुद्धपरिपूर्ण सच्चिदानन्दाद्वयाय परमशान्तस्वरूपाय तेजोरूपाय तेजोमयाय जय जय रुद्र महारौद्र भद्रावतार महाभैरव काल भैरव कल्पांत भैरव कपालमालाधर खट्वांग खड्गचर्म पाशांकुशडमरु शूलचाप बाण गदा शक्तिभिन्दिपाल तोमर मुसल मुद्गर पाश परिघभूषण्डि शतघ्नि चक्राद्यायुध भीषणकर सहस्रमुखदंष्ट्राकरालवदन विकटाट्टहास विस्फारित ब्रह्माण्डमण्डल नागेन्द्र कुंडल नागेन्द्र हार नागेन्द्र वलय नागेन्द्र चरमधर मृत्युंजय त्र्यंबक त्रिपुरांतक विश्वरूप विरूपाक्ष विश्वेश्वर वृषभवाहन विषविभूषण विश्वतो मुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युम अपमृत्युभयं नाशय नाशय चोरभयं उत्सादय विषसर्पभयं शमय शमय चोरान् मारय मारय मम शत्रून् उच्चाटय त्रिशूलेन विदारय विदारय कुठारेण भिन्धि भिन्धि खड्गेन छिन्दि छिन्दि खट्वाङ्गेन विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः संताडय रक्षांसि भीषयाशेषभूतानि विद्रावय कुष्माण्डवेतालमारीचगण ब्रह्मराक्षसगणान् संत्रासय मम अभयं कुरु वित्रस्तं माम् आश्वासय नरकमहाभयान् माम् उद्धर सञ्जीवय क्षुत्रुडभ्यां माम् आप्याय दुःखातुरं माम् आनन्दय शिवकवचेन मामाच्छादय मृत्युञ्जय त्र्यम्बक सदाशिव नमस्ते वृषभोवाच इत्येतत् कवचं शैवं वरदं व्यावृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यस्सदा धारयन्मर्त्यशैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षणायुः प्राप्तमृत्युर्वा महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं सदैवैरपि पूज्यते
महापातकसङ्घातैर्मुच्यते चोपपातकैः देहान्ते मुक्तिमाप्नोति शिववर्मानुभावतः त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्य श्रेयोऽवाप्स्यसि सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनं पुनश्च भस्म सम्मन्त्र्य तदङ्गं परितोस्पृशत् गजानां षट्सहस्रस्य द्विगुणस्य बलं ददौ भस्मप्रभावात् संताप्त बलैश्वर्यधृतिस्मृतिः स राजपुत्रशुशुभे शरदर्कैव श्रिया तमाह प्राञ्जलिं भूयस्य योगी नृपनन्दनम् एष खड्गो मया दत्तस्तपो मन्त्रानुभावितः शितधारम् इमं खड्गं यस्मै दर्शयेसे स्फुटं ससुद्यो म्रियते शत्रुः साक्षान्नृत्रपि स्वयम् अस्य शङ्खस्य निर्हादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्रा विचेतनः खड्गशङ्खा विमो दिव्यौ प्रसन्यविनाशनौ आत्मसैन्यस्य पक्षाणां शौर्यतेजो विवर्धनौ एतयोश्च प्रभावेण शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्यात् शत्रुसैन्यं विजेष्यसि प्राप्य सिंहासनं पित्र्यं गुप्तासि पृथिवीम् इमाम् इति भद्रायुषं सम्यग् अनुशास्य समातृकं ताभ्यां सम्पूजितस्सोऽथ योगी स्वैरगत्रिययौ इति श्रीस्कन्दपुराणे ब्रह्मोत्तरखण्डे शिवकवचं समाप्तं। श्रीसाम्ब सदाशिवार्पणमस्तु। शुभं भवतु। ॐ नमः शिवाय।